श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ पंचदशोऽध्यायः। श्रीशुक उवाच भरतस्यात्मजः सुमतिर्नामाभिहितो यमुहवावकेजित्पाखण्डिन ऋषभपदवीम् अनुवर्तमानं चाणार्य अवेदसमाम्नातां देवतां स्वमनीषया पापीयस्य कलौ कल्पयिष्यन्ति। तस्माद्वृद्धसेनायां देवताचिन्नाम पुत्रो भवति। अथासुर्यां तत्तनयो देवद्युम्नस्ततो धेनुमत्यां सुतः परमेष्ठी तस्य सुवर्चरायां प्रतीह उपजातः। य आत्मविद्यामाख्याय स्वयं संशुद्धो महापुरुषमनुसस्मार। प्रतीहात् सुवर्चरायां प्रतिहर्त्रादयः त्रय आसन्निज्या कोविदाः सूनवः। प्रतिहर्तुस्तुत्यामजभूमाणो अजनिषातां भूम्नर्षिकुल्यायाम् उत्कीथः। ततः प्रस्तावो देवकुल्यायां प्रस्तावान्नियुत्सायां हृदयज आसीद्विभोः विभोरत्याञ्च पृथुषेणः। तस्मान्नक्त आकूत्यां यज्ञे नक्तादृतिपुत्रो गयो राजर्षिप्रवर उदारश्रवा अजायत। साक्षात् भगवतो विष्णोर्जगद्रिरक्षिषया गृहीतसत्त्वस्य कलात्मवत्वादिलक्षणेन महापुरुषतां प्राप्तः। स वै स्वधर्मेण प्रजापालनपोषणप्रीणनोपलालनानुशासनलक्षणेनेज्यादिना च भगवति महापुरुषे परावरे ब्रह्मणि सर्वात्मनार्पितपरमार्थरक्षणेन ब्रह्मविच्चरणानुसेवया आपादितभगवद्भक्तियोगेन चाभीक्ष्णशः परिभावितादिशुद्धमतिः उपरतानात्म्य आत्मनि स्वयमुपलभ्यमानब्रह्मात्मानुभवोऽपि निरभिमान एवमवनिमजूगुपते। तस्येमां गाथां पाण्डवेयपुराविद उपगायन्ति। गयं नृपः कः प्रतियाति कर्मभिः यज्वाभिमानी बहुविद्धर्मगोप्ता। समागतः श्रीसरसस्पतिः सतां सत्सेवकोऽन्यो भगवत्कलामृते यमभ्यषिञ्चन् परया मुदा सतीः सत्याशिषो दक्षकन्याः सरिद्भिः। यस्य प्रजानां दुदुहेधराशिषो निराशिषो गुणवत्सस्नुतोधाः छन्दांस्य कामस्य जयस्य कामाने दुदुहुराजः कृरथो बलिं नृपाः। प्रत्यञ्चिता युधिधर्मेण विप्रा यदाशिषां षष्ठमंशं परेत्य यस्याध्वरे भगवानध्वरात्मा मघोनिमाद्यत्युरुसोमपीठे श्रद्धाविशुद्धाचरभक्तियोग समर्पितेज्याफलमाजहार। यत्प्रीणनाद्बर्हिषि देवतिर्यं मनुष्यवीरुतृणमाविरुञ्चाते प्रीयेत सद्यः सह विश्वजीवः। प्रीतस्वयं प्रीतिमगाद्गयस्य गयाद्गयन्त्यां चित्ररथः सुगतिरवरोधन इति त्रयः पुत्रा बभूवुः। चित्ररथादूर्णायां सम्राडजनिष्ठ तत उत्कलायां मरीचिः मरीचेर्बिन्दुमत्यां बिन्दुमानुदपद्यत। तस्मात् सरघायां मधुर्नामा भवन्ने मधोः सुमनसि वीरव्रतः। ततो भोजायां मन्थुप्रमन्थु जज्ञाते मन्थोः सत्यायां भौवनः। ततो दूषणायां त्वष्टाजनिष्ठ त्वष्टुर्विरोचनायां विरजो विरजस्य शतजित्प्रवरं पुत्रशतं कन्या च विषूच्यां किल जातं। तत्रायं श्लोकः प्रयव्रतं वंशमिमं विरजश्चरमोद्भवः अकरोदत्यलं कीर्त्या विष्णुस्सुरगणं यथा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे पंचदशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसंकीर्तनं गोविन्द गोविन्द।